हरि ओम श्री गुरुभ्यो नमः। भगवद्गीता चतुर्थोऽध्यायः श्लोकं 18। कर्मण्यकर्म यः पश्येत् कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृत् स युक्तः कृत्स्नकर्मकृत् कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृत् स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृत् कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्मकृत्